यो नमः। हरः ॐ। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणम् अश्वपूर्वां रमद्यामस्ति नादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषताम् कांसोऽस्मितां हिरण्यप्राकारमार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामियोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रवर्जे लक्ष्मीर्मेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाक्ष बाह्या अलक्ष्मी उपैतु मां देवसखकीर्तिस्तमनिना सह प्रादुर्भूतोऽस्मि रासेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीयं सर्वभूतानां त्वामियोपह्वये श्रियं मनसः काममाकोटिं वाचः सत्यमशीमहि पशूनागुं रूपमन्नस्य मयि श्रेतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्सृजन्ति स्निग्धानि चिक्लै तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषाणम् यशुचिप्रेतो भूत्वा जुहुलादाजमन्महम् श्रियं पञ्चदशर्चञ्च श्रीकामा शतपञ्चवेत् आनन्दकर्दमच्चैव चिक्लैतैति विश्रुताः ऋषयस्ते त्रयः पुत्रा स्वयं श्रीदेवी देवता पद्मासने पद्मऊरो पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभान्यम् अश्वदायि च गोदायि धनदायि महाधने धनमे श्रुतां देहि सर्वकामार्थसिद्धये पुत्रपौत्रधनधान्यम् अष्टैश्वर्यजाविगोहृदम् प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्नि सर्वाभां श्रीमहालक्ष्मीर्मुपास्महे धनमग्निर्धनं वायु धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वर्णं धनमश्नुते वैनतेय सोमं पिबत रुद्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनि न क्रोधो न च माचर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावर्धितो अभ्रस्तविवृतः रोहन्तु सर्वबीजान्यव ब्रह्मर्दिशोदयि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय दाक्षि विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्मं मयि सन्निधस्व या सा पद्मासनस्था विपुलकटिकटी पद्मपत्राय दाक्षि गम्भीरावर्धना विस्तरवर्णमिता शुभवस्तोत्तरीया लक्ष्मीर्दिव्यै गजेन्द्रै मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम श्रुतगृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूत समस्त देववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्र गङ्गाधरां तां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर् श्रीलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी च प्रसन्ना मम सर्वदा वराङ्कुशोपाशमहीमुद्रां करे गान्ध्रीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रं भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। ओम शांति शांति शांति।